ॐ यो वां पुष्पं वेद पुष्पान् प्रजावान् पुष्पान् भवति चन्द्रमा वा अवां पुष्पं पुष्पवान् प्रजावान् पुष्पान् भवति यज्ञं वेद यो वाम् आयतनं वेद आयतनवान् भवति अग्निर्वा अवाम् आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति यज्ञं वेद यो वाम् आयतनं वेद आयतनवान् भवति वायुर्वा अवाम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति यज्ञं वेद यो वाम् आयतनं वेद आयतनवान् भवति अतो वै सपन्नवाम् आयतनवान् भवति यो मुच्यतवद आयतनं वेद आयतनवान् भवति आपो वा अमुच्यतवद आयतनवान् भवति यज्ञं वेद यो वाम् आयतनं वेद आयतनवान् भवति चन्द्रमा वा अवाम् आयतनवान् भवति यच्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनवान् भवति यज्ञं वेद यो वाम् आयतनं वेद आयतनवान् भवति नक्षत्राणि वा अवाम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनवान् भवति यज्ञं वेद यो वाम् आयतनं वेद आयतनवान् भवति पर्जन्यो वा अवाम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनवान् भवति यज्ञं वेद यो वाम् आयतनं वेद आयतनवान् भवति संवत्सरो वा अवाम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनवान् भवति यज्ञं वेद यो क्षुणावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति ॐ शान्ति शान्ति शान्तिः